निमेषद्वयं प्रतीक्षामहे। तथैव सर, यस्। प्रणामाः। अधुना वयम् आरभामहे। अत्र द्वितीयाध्यायस्य आरम्भः अस्माभिः कृतः। द्वितीयाध्याये द्वितीयमान्धिकम्। प्रथमं सूत्रम् एकवारम् अस्माभिः दृष्टं, तथापि अद्य कथाप्रारम्भे किञ्चित् पूर्वकथानुवादः इतिवत् पुनरेकवारं परामर्शामहे। पुष्पवस्त्रयोः सतिसन्निकर्षे गुणान्तरा अप्रादुर्भावः वस्त्रे गन्धाभावलिङ्गम्। तत्र वस्तुतः भूतानां लक्षणानि इदानीं प्रोक्तानि। पृथिव्यां गन्धः, जले शीतस्पर्शः, तेजसि उष्णस्पर्शः, वायौ अनुष्णाशीतस्पर्शः, शब्दः आकाशस्य इत्येवं भूतवस्तूनां भूतद्रव्याणां लक्षणानि प्रोक्तानि। तत्र इमानि लक्षणानि गन्धादिरूपाणि लक्षणानि परीक्षणीयानि सन्ति। तत्र पृथिव्यां लक्षणं गन्धश्चेत् गन्धः पृथिवीमात्रे ग्राह्यः, अर्थात् पृथिवीधर्मः स्यात्। पृथिव्याः अनितरसाधारणः धर्मः स्यात्, असाधारणधर्मः स्यात्। अर्थात् सर्वत्र पृथिव्याम् उपलभ्येत, पृथिवीतरे द्रव्ये नोपलभ्येत च। गन्ध एवं उष्णस्पर्शादिकमपि अथवा शीतस्पर्शादिकमपि। कदाचित् शिलातलादिषु शीतस्पर्शः अनुभूयते, उष्णस्पर्शश्च। दिवा सूर्यातपे शिला तप्ता सती उष्णस्पर्शवती भवति। रात्रौ सैव शिला शीतस्पर्शवती भवति। एवञ्च पृथिव्याम् उष्णस्पर्श शीतस्पर्शादिकं दृश्यते इति तत् जलतेजसोः कथं लक्षणं स्यात्। एवं पृथिव्यां यः गन्धः अनुभूयते सः क्वचित् पृथिव्याम् अनुभूयते, क्वचित् पृथिव्यां नास्ति। वस्त्रे गन्धो नानुभूयते, पुष्पेषु गन्धो अनुभूयते। एवं पुष्पादिषु अनुभूयमानः गन्धः कदाचित् वायुवादिष्वपि अनुभूयते। वायुः सुरभिरनुभूयते, जलमपि सुरभि, तीर्थादिषु जलमपि सुरभि अनुभूयते। एवञ्च सौरभ्यादिकं सौरभ्यादिगन्धविशेषः जले वायुवादिषु च अनुभूयते इत्यतः कथं पृथ्वीलक्षणं तत् इति प्रश्नः सम्भवति। अतः गुणानां स्वाभाविकत्वम् औपाधिकत्वं च प्रतिपाद्य कस्मिन् अधिकरणे गुणानां स्वाभाविकत्वं तस्य अधिकरणस्य तद्गन्धादिकं लक्षणं भवति, अन्यत्र च औपाधिकत्वे तस्य लक्षणत्वं नास्ति इति वक्तुम् इदानीम् एतानि सूत्राणि प्रवर्तन्ते। तत्र प्रथमं सूत्रं सोदाहरणम् उपपादयति। वस्त्रे स्वाभाविको गन्धो नास्ति, परन्तु पुष्पसंयोगे सति गन्धो अनुभूयते।
अतः वस्त्रे गन्धः अस्ति न वा इति विचारे क्रियमाणे वस्त्रे गन्धः अस्ति वा न वा इति चेत् वस्त्रे पुष्पवस्त्रयोः संयोगे सन्निकर्षे सत्तेव गन्धः अनुभूयते तस्मात् वास्तविक स्वाभाविक गन्धः वस्त्रे नास्ति वस्त्रे गन्धाभावलिङ्गम् एवञ्च वायौ वा यथा यथा इति उदाहरणं दत्त्वा वस्त्रे यथा गन्धो नास्ति वस्तुतः वस्त्रेपि पृथ्वीत्वात् ईषद्गन्धः अस्त्येव अथवा गन्धाधिकरण वृत्तिजातिस्तावद् अस्त्येव तस्मात् वस्त्रे गन्धो नास्ति इत्यत्र न तात्पर्यं परन्तु यादृशो गन्धः सुरभिर्गन्धः पुष्पे अनुभूयते तादृशः गन्धः वस्त्रे न अनुभूयते संयोगे सत्येव पुष्प संयोगे सत्येव तस्मिन् अनुभूयते तस्मात् एवं उदाहरणेन किं लिङ्गम् उत उक्तं गुणान्तर अप्रादुर्भाव इति गुणान्तरात् कारणगुणात् अप्रादुर्भावः अनुत्पत्तिः अर्थात् वस्त्रे यदि स्वाभाविको गन्धः स्यात् तर्हि पुष्पसंयोगेन तत्र गन्धानुभवो न स्यात् अपितु यदा वस्त्रोत्पत्तिर्जाता तदा वस्त्रावयवेषु तन्तुषु एव उपलभ्यमानः गन्धः वस्त्रेऽपि गन्धम् उत्पादयेत् यथा नीलरूपं तन्तुषु विद्यमानं नीलरूपं पटेऽपि तेभ्यः तन्तुभ्यः उत्पद्यमाने पटेऽपि नीलरूपम् उत्पादयति तथा तन्तुषु विद्यमानः सुरभिर्गन्धः पटेऽपि वस्त्रेऽपि कारणगुणपूर्वकत्वात् गुणस्य वस्त्रेऽपि गन्धम् उत्पादयेत् यदा तथा वस्त्रेऽपि गन्धम् उत्पादयेत् तदा तस्य गन्धस्य स्वाभाविकत्वं स्वीकर्तुं शक्यते एवञ्च अत्र प्रकृतं गन्धस्य स्वाभाविकत्वं नास्ति किमर्थं कारणगुणपूर्वकत्वाभावात् तदेव उक्तं गुणान्तर अप्रादुर्भावः अर्थात् कार्यकारणगुणेन कारणगुणान्तरं नाम कारणगुणः तादृश कारणगुणात् प्रादुर्भावः अस्य नास्ति तेन कारणेन वस्त्रे गन्धाभावः अर्थात् वस्त्रे स्वाभाविक गन्धो नास्ति इत्यर्थः एवञ्च वस्त्रे गन्धाभावलिङ्गं नाम वस्त्रे स्वाभाविक गन्धो नास्ति इत्यर्थः तथा च विवतः गन्धः न वस्त्रसमवेतः तदवयव गुण अजन्य विशेष गुणत्वात् यतः गन्धः यद् वस्त्रे अनुभूयते सः पुष्पसंयोगमात्रेण वस्त्रे अनुभूयते न तु सः गन्धः तदवयवभूत वस्त्र अवयवभूत तन्तूनां गुणेभ्यः तस्य गन्धस्य जननं न जातम् तदवयव गुण अजन्य विशेष गुणत्वात् गन्धस्य वस्त्रे विद्यमानः गन्धः पुष्पसंयोग प्रयुक्तः न तु स्वाभाविकः अतः वस्त्रसमवेतो नास्ति इति यथा निर्णीयते तथा तेन दृष्टान्तेन वायुवादिष्वपि अनुभूयमानः गन्धः पृथ्वी संयोगेनैव तत्र अनुभूयते न तु स्वाभाविकरूपेण तत्र गन्धः शववेतो नास्ति एवञ्च पुष्पवस्त्रयोः सति संयोगसन्निकर्षे गुणान्तर अप्रादुर्भावः वस्त्रे गन्धाभावलिङ्गम् गुणान्तर अनुत्पत्तिः अर्थात् गुणपूर्वकत्वाभावः इति हेतुः कुत्र गन्धाभावे हेतुः
वस्त्रे गन्धाभावे लिंगम हेतु कः इत्युक्ते गुणांतर अप्रादुर्भावः अर्थात कारण गुण पूर्वकत्वाभावः। तर्हि कथं जातम् इत्युक्ते पुष्पसन्निकर्षे सत्येव जातः। तस्मात् पुष्पसन्निकर्ष रूप उपाधि प्रयुक्तः वस्त्रे गन्धः पुष्पसंयोग रूप उपाधि प्रयुक्तः न तु कारण गुण पूर्वकः। तस्मात् कारण गुण पूर्वकत्वाभावात् वस्त्रे गन्धाभावः स्वाभाविक गन्धो नास्ति इति एतस्य सूत्रस्य मान्त्रवर्णिकः अर्थः। अवगतं खलु? एवञ्च पुष्पवस्त्रयोः सति सन्निकर्षे गुणान्तर अप्रादुर्भावः वस्त्रे गन्धाभावे लिंगम् इति सूत्रं व्याख्यातम्। एतदुदाहरणेन वायुवादिष्वपि अनुभूयमानः गन्धः न तत्र समवेतः, तस्मात् तल्लक्षणं भवितुं नार्हति। तर्हि वस्त्रं तावत् पृथ्वी खलु, तत्र गन्धः अनुभूयते, गन्धः स्यादेव चेत् अस्ति, तत्र वस्त्रेषु गन्धः अस्त्येव, समवेतः अस्त्येव, स गन्धः अस्माभिः कदाचित् अनुद्भूतत्वात् नानुभूयते, उद्भूतत्वाभावात् नानुभूयते। कदाचित् नास्ति शिलाखण्डादिषु नास्ति चेत्, वज्रादिषु गन्ध एव नास्ति चेत्, नास्ति इति वादश्चेत् आस्तां तावत् तत्र गन्धवद्वृत्ति द्रव्यत्व व्याप्य जातिः नाम पृथ्वीत्व जातिः, तादृश पृथ्वीत्व जातिस्तावत् तत्र अस्ति। एवञ्च गन्धवत्वं लक्षणं भवितुम् अर्हति इति गन्धवद्वृत्ति द्रव्यत्व व्याप्य जातिमत्वम् इति जातिघटितलक्षणं कृत्वा तत्र अव्याप्तिर्वार्यते। एवञ्च अव्याप्तिः एकत्र वारिता, अतिव्याप्तिरपि वारिता। एवं उभयत्र अव्याप्त अतिव्याप्तिवारणपूर्वकं गन्धस्य पृथ्वीलक्षणत्वं सम्पादितं परीक्षितं च। एवं व्यवस्थितः पृथिव्यां गन्धः, पृथिव्यधिकरणे पृथिव्यां पृथ्वी समवेतः गन्धः लक्षणम् इति तात्पर्यम्। पृथ्वी व्यवस्थितः अर्थात् व्यवस्थितः नाम प्रमाणपूर्वकं परीक्षितः, परिच्छिन्नश्च अर्थात् निश्चितश्च निर्धारितश्च। व्यवस्थितः नाम प्रमाणपूर्वकं परीक्षितः निर्धारितश्च पृथिव्यां गन्धः लक्षणमिति। एवञ्च सजातीय विजातीय व्यावर्तकत्वेन गन्धः लक्षणं भवति इत्यर्थः। एवञ्च जलादिषु गन्धो नास्ति, पृथिव्यां केवलं गन्धो वर्तते, पृथिव्यां सर्वत्र वर्तते इति व्यवस्थितः, प्रमाणैः परीक्षितः, निश्चितश्च इत्यर्थः। तर्हि एकम् उदाहरणं दत्तम्, उदाहरणपूर्वकम् एवं पृथिव्यां गन्धः परीक्ष्य व्यवस्थापितः। अनेन पृथिव्यां गन्धः न औपाधिकः इत्युक्तम्। पृथिव्यां गन्धः स्वाभाविक एव भवति इति स्वभावात्, अर्थात् समवायसम्बन्धेन तिष्ठति। नैयायिकानां मते स्वभावो नाम, वैशेषिकाणां मते, क्षम्यतां, वैशेषिकाणां मते एकस्य द्रव्यस्य स्वभावः नाम समवायसम्बन्धेन धर्मः यः भवति सः स्वभावः इत्युच्यते। समवायेतरसम्बन्धेन यः कोऽपि धर्मः भवति सः औपाधिकः नैमित्तिकः इत्युच्यते। यश्च स्वाभाविको धर्मः सः प्रथमक्षण द्रव्यस्य उत्पत्तेः द्वितीयक्षणमारभ्य तिष्ठति। एवञ्च समवायसम्बन्धेन तिष्ठति। समवायसम्बन्धेन विद्यमानः धर्मः स्वाभाविकः, सर्वमन्यत् औपाधिकः इत्यर्थः। एतेन उष्णता व्याख्याता। एतेन एवं रूपेण हेतुना अस्यैव एवं पूर्वोक्त हेतुः अचिदिश्यते। अचिदेशः नाम पूर्वोक्तरीत्या एव अग्रेपि अनुसन्धेयम् इत्यर्थः। उष्णता व्याख्याता अर्थात् उष्णत्वं तेजसः लक्षणम् इति व्याख्यातम्। कथम् इत्युक्ते शिलादिषु पर्वतशिलादौ
दिवाकाले सूर्यप्रभावेण उष्णत्वम् अनुभूयते, रात्रौ तावत् तदेव शिलातलं शीतलं भवति। तर्हि तत्र कः स्वाभाविको धर्मः इत्युक्ते उष्णत्वं शीतत्वं च पृथिवीशिलातले न स्वाभाविको धर्मः, औपाधिकः। किमर्थं? यदा च सूर्यातपसंसर्गः तदानीमेव तत्र उष्णत्वम् अनुभूयते। यदा च रात्रौ सूर्यातपसम्बन्धाभावः विशिष्य शीतलवायुसम्बन्धश्च तदानीं शीतत्वम् अनुभूयते। तर्हि वायौ शीतस्पर्शः कथम् इत्युक्ते यदा च वायौ जलस्पर्शो जायते तदानीं तस्य शीतलत्वम्। एवञ्च तत्सम्बन्धात् शिलातलस्यापि शीतलत्वम्। एवञ्च शिलातले दिवा प्रतीयमानः, दिवा अनुभूयमानः उष्णस्पर्शः, रात्रौ प्रतीयमानः अनुभूयमानश्च शीतस्पर्शः, इत्येतदुभयमपि औपाधिकं, स्वाभाविकं न। तस्मात् स्वाभाविकं कुत्र इत्युक्ते उष्णता तेजसि स्वाभाविकी, शीतत्वं शैत्यं तेजस जले स्वाभाविकी, जले स्वाभाविकं। तस्मात् तत्रैव तेषां लक्षणत्वम् इति प्रतिपादितम्। तदेव अत्र उक्तम्, एतेन उष्णता व्याख्याता, उष्णतापि क्वचित् उपाधिनिमित्ता क्वचिच्च स्वाभाविकी इति द्रष्टव्यम्। पृथिव्यां वायौ च उष्णता उपाधिनिमित्तम्, अन्यत्र च सूर्ये आतपे स्वाभाविकत्वम्। अतः तेजसः उष्णता लक्षणम् इत्यर्थः। अतः तेजसः उष्णता लक्षणम्। एवमेव अप्सु शीतता लक्षणम्, अप्सु शीतता लक्षणम् इति। एतावत्पर्यन्तं पूर्वं तावत् शब्दगुणकमाकाशम् इति कथनेन आकाशस्य शब्दबलादेव आकाशस्य अनुमानकारणात् पृथक् तत्र परीक्षा न कृता। केवलं सामान्यजनानां संशयः अत्रैव भवति, स्पर्शे अनन्तरं रूपे गन्धे च। अतः अत्रैव व्याख्यानं कृतम्, अत्रैव विचारः कृतः। शब्दे तथा औपाधिक अनौपाधिक भेदेन शब्दस्य प्रसङ्गः एव नास्ति, पृथिव्यां शब्देव नास्ति। यदि अस्ति चेत् मृदङ्गादिषु श्रूयते चेत् तदपि व्याख्यातं पूर्वं। तस्मात् शब्दविषये इदानीं पुनः चर्चा न कृता, पूर्वं तद्विषये चर्चायाः कृतत्वात्। अधुना भूतद्रव्याणि परित्यज्य समाप्य अपरस्मिन् अपरं युगपच्चिरं क्षिप्रमिति काललिङ्गानि, अपरस्मिन् अपरं युगपच्चिरं क्षिप्रमिति च काललिङ्गानि इति षष्ठं सूत्रम्। तदेवं कारणगुणपूर्वकाः स्पर्शवतां विशेषगुणाः गन्धादयः पृथिव्यादीनां लक्षणानि इत्युक्तम्। एतावत्पर्यन्तं कारणगुणपूर्वकत्वं यस्य धर्मस्य भवति, यस्य गुणस्य भवति, अर्थात् यस्मिन् द्रव्ये यः गुणः कारणगुणपूर्वको भवति स एव तत्र स्वाभाविकः इत्युच्यते। उदाहरणं वस्त्रे यद्रूपं तद्रूपं साक्षात् वस्त्रे न उत्पद्यते, अपितु वस्त्रस्य यानि कारणानि, समवायिकारणानि, तन्तवः, तन्तुषु यद्रूपं भवति तदेव रूपं, तज्जातीयं रूपं कारणगुणपूर्वकं भवति, तज्जातीयं रूपं तादृशतन्तुजन्ये पटे वस्त्रे उत्पद्यते। तस्मात् तन्तुभ्यः पटः जायते,
तन्तुरूपात् पटरूपं जायते। एवञ्च कारणगुणपूर्वकः भवति कार्ये वस्त्रे गुणः गन्धः रूपञ्च। एवञ्च कारणगुणपूर्वकत्वं यस्य यस्य गुणस्य भवति द्रव्ये सर्वोऽपि गुणः तत्र स्वाभाविकः इति स्वीकर्तव्यः। यश्च कारणगुणपूर्वको न भवति सः उपाधिकः इति वक्तुं शक्यते। एवं विशेषगुणाः गन्धादयः स्वाभाविकत्वात् लक्षणानि भवन्ति इति पूर्वमुक्तम्। इदानीं क्रमप्राप्तं काललक्षणप्रकरणम् आरभमाणः। काललक्षणं कथयति। किं काललक्षणं? काललिङ्गानि कानि भवन्ति इत्युक्ते अपरस्मिन् अपरं युगपत् चिरं क्षिप्रम् इति काललिङ्गानि। इति किम् इत्युक्ते इतिकारः ज्ञानप्रकारपरः। एवञ्च तथा च अपरं अपरस्मिन् अपरं परम इति अर्थात अपरमिति परमिति अपरस्मिन् अपरमिति युगपत् इति चिरमिति क्षिप्रमिति च ये प्रत्ययाः भवन्ति ते प्रत्ययाः काललिङ्गानि कालस्य हेतवः कालस्य लिङ्गानि अनुमानरूपाणि लिङ्गानि। तत्र परापर प्रत्यय अर्थात अयम अपरः अयम परः अपरस्मिन् अयम अपरः अयम परः इति बुद्धिः या भवति ये प्रत्ययाः भवन्ति ते प्रत्ययाः किं निमित्तीकृत्य भवन्ति इति विचारः क्रियते। तदानीं कालः तत्र स्वीकर्तव्यः। युगपत् इमौ द्वौ युगपत् जायेते इमौ द्वौ युगपत् जातौ इमौ द्वौ युगपत् गच्छतः इति युगपत् शब्दस्य प्रयोगः क्रियते। एवञ्च युगपत् इति प्रत्ययः वर्तते। युगपत् इति प्रत्ययः प्रतीतिः अस्माकं वर्तते बुद्धिः। इदं चिरं तिष्ठति इति बहुकालं तिष्ठति इति प्रत्ययः। अत्र कुत्रापि कालशब्दो न स्थापितः, परन्तु क्षिप्रं गच्छति शीघ्रं गच्छति इत्येवं ये प्रत्ययाः प्रतीतयः विद्यन्ते कालविषयकाः प्रतीतयः एतादृश प्रतीतयः प्रत्ययाः एव काललिङ्गानि। अर्थात् कालम् अनुमितं भवति। कालम् अनुमानगम्यं। कालः अनुमानगम्यः। कालः साक्षात् केनापि इन्द्रियेण न गृह्यते। कालस्य गणनां वयं कुर्मः, परन्तु कालं प्रत्यक्षेण न अनुभवामः। कोऽपि इन्द्रियेण कालं न प्रत्यक्षी साक्षात् कर्तुं शक्नोति। न स्पर्शानुभवः कालस्य, न वा चक्षुरिन्द्रियेण ग्रहणं, न श्रोत्रेन्द्रियेण, न वा अन्येन इन्द्रियेण रासेन वा घ्राणेन वा कालस्य ग्रहणम्। एवञ्च पञ्चभिरपि इन्द्रियैः बाह्येन्द्रियैः कालस्य ग्रहणं न भवति इत्यतः कालग्रहणम् अतीन्द्रियं कालस्तावत् अतीन्द्रियः। अतीन्द्रियस्य कालस्य कथं ग्रहणम् इति चेत् अस्माकं प्रत्ययाः सन्ति। कीदृशः प्रत्ययः? अयं परः अयम् अपरः इति। कालतः अयं परः अयम् अपरः इति।
अयं पूर्वमागतः, अयं अपर अयं परस्मादागतः, तस्मादनन्तरमागतः, अयं पूर्वम् अयम् अनन्तरम्, एवम् अयम् इमौ युगपत्, इमौ यमलौ युगपत् उत्पन्नौ, युगपत् शब्दः। एवञ्च समकालम्, एवञ्च काल, यद्यपि कालः प्रत्यक्षसिद्धो नास्ति तथापि कालस्य प्रतीतयः सन्ति। कालप्रतीते एव कालस्य अस्तित्वे मानम् इत्यर्थः। अन्यथा एतेषां प्रतीतीनां कथं निर्वहणम् इति प्रश्नः स्यात्। एवञ्च बहुतर तपन परिस्पन्दान्तरित जन्मनि स्थविरे युवानम् अवधिं कृत्वा परत्वम् उत्पद्यते। तच्च परत्वम् असमवायिकारण सापेक्षं न च रूपाद्यसमवायिकारणं व्यभिचारात् त्रयाणां गन्धादीनां वायो परत्वानो अनुत्पादकत्वात्। तत्र वयं किञ्चित् पिण्डं पश्यामः, किञ्चित् पिण्डं नाम शरीरविशेषं पश्यामः। तत्र अयं शरीरविशेषः अन्यशरीरविशेषादपि अधिकसूर्यपरिस्पन्दं स्पृष्टवान् अस्ति। अर्थात् यस्य शरीरस्य अधिकदिनानां स्पर्शः अस्ति, अधिकदिनानाः, दिनः नाम सूर्यः, अधिकदिनानां सूर्यस्पर्शः वर्तते, सूर्यपरिस्पन्दः यथा यथा जायते तथा दिनः इत्युच्यते। एवञ्च अधिकसूर्यपरिस्पन्दः यस्य शरीरस्य स्पर्शे जातः तस्य शरीरस्य परत्वम् अस्माभिः उच्यते, अयं परः इत्युच्यते, अन्यः अयम् अपरः इत्युच्यते। एवञ्च तादृश बहुतर तपन, तपन नाम सूर्यः, परिस्पन्दान्तरित जन्मनि स्थाविरे युवानम् अवधीकृत्य, सः तु वृद्धः, अत्यन्तं वृद्धः, युवानम् अवधीकृत्य अयं परः इत्युच्यते। सर्वथा कश्चित् परः अपरः इति न भवति। परत्वम् अपरत्वं च सापेक्षधर्मः। एनं दृष्ट्वा इतः एतस्यापेक्षया अयं परः इति वक्तुं शक्यते, अयम् एतस्यापेक्षया अयम् अपरः इति वक्तुं शक्यते। यथा अङ्गुलिद्वयं वयं भवन्तः पश्यन्तु, अनयोरङ्गुल्योर्मध्ये कतरत् उच्चः इत्युक्ते इदम् अनयोर्मध्ये इदं दीर्घः, इदं ह्रस्वम्। एवञ्च दीर्घत्वं ह्रस्वत्वं च सापेक्षम्, एतदपेक्षया एतत् दीर्घं, परन्तु एतदपेक्षयापि एतत् दीर्घम्। अनयोर्मध्ये एतदपेक्षया एतत् दीर्घम्, एतदपेक्षया एतत् ह्रस्वम्। एवञ्च ह्रस्वं ह्रस्वत्वं दीर्घत्वम् इति धर्मः अस्याम् अङ्गुल्यां न सापेक्षधर्मः। एतस्यापेक्षया दीर्घत्वम्, एतस्यापेक्षया ह्रस्वत्वम् इति उभयधर्मः वर्तते। ह्रस्वत्वं दीर्घत्वं च इति नियतधर्मो नास्ति, सः सापेक्षः धर्मः। अन्यद्वस्तु अपेक्षैव तस्य धर्मस्य निर्धारणं कर्तुं शक्यते। एवञ्च परत्वम् अपरत्वं च इति एवमेव, यः प्रथम उत्पन्नः सः परः, अनन्तरम् उत्पन्नः अपरः इति परस्पर सापेक्षधर्माः भवन्ति। तादृशं परत्वम् अपरत्वं च कमाश्रित्य, किं निमित्तीकृत्य भवति, तस्य किञ्चित् कारणम् अपेक्षितं। तच्च कारणं समवायिकारणं न, समवायिकारणं तत्र तदेव भवति। असमवायिकारणं किम् इति पृष्टे असमवायिकारणसापेक्ष असमवायिकारणञ्च कालः इति वक्तव्यम्। किमर्थं पृथिव्यादिकं न भवति इत्युक्ते पृथिव्यादिकारणानि न भवन्ति। पृथिवीसम्बन्धो वा जलादिसम्बन्धो वा आकाशसम्बन्धो वा एतादृशं व्यवहारं न जनन्ति। किमर्थम्? आकाशं तटस्थं भवति, सर्वदैव तस्य विद्यमानत्वात् तस्य सम्बन्धः सर्वदा वर्तते इत्यतः कथं तयोर्मध्ये भेदः सम्पादयितुं शक्यते परः अपरः इति। तस्मात् कालः इति पृथक् कश्चित् द्रव्यम् अपेक्षिते, यस्य द्रव्यस्य
संबंधेन द्रव्ये इतरद्रव्येषु परत्वम् अपरत्वं च भवति इति कालः स्वीकरणीयः। एवञ्च कालस्य ग्रहणं तावत् आपेक्षिक धर्मनिर्वहणार्थम् आपेक्षिक धर्मनिर्वहणार्थं कालः अङ्गीकर्तव्यः। कालाभावे अयम् अपरः अयं परः इति आपेक्षिकधर्मव्यवस्था न सम्भवति, तेन प्रतीतिव्यवस्था च न सम्भवति इति तात्पर्यम्। तदेव अत्र विस्तृतं व्याख्यातं। तत्र कालाभावे किं भवति? कालः इति किञ्चित् द्रव्यमेव नाङ्गीकृतं। किं भवति इत्युक्ते इमाः प्रतीतयः कथं योजनीयाः? इदं चिरं जीवति, व्यासः चिरं जीवति इति चिरकालमिति कालस्य द्रव्यस्य भावे चिरं जीवति इति कोऽर्थः गृह्यते इति प्रश्नः भवति। तस्मात् शब्दानां कश्चित् अपर्थः अपेक्षितः इत्यतः स च अर्थः यदि नास्ति तर्हि तत्स्थाने कथं निर्दुष्टः व्यवहारः सम्भवति? तस्मात् एतादृशव्यवहारनिर्वहणार्थम् अतीव परापरव्यवहारहेतुः कालः इति तर्कसङ्ग्रहे प्रतिपादितम्। द्रव्यत्वनित्यत्वे वायुना व्याख्याते। एवमेव पूर्वं द्रव्यत्वं नित्यत्वम् एतेषां द्रव्याणां कथं सम्भवति इत्युक्ते वायुव्याख्यानकाले विस्तृततया द्रव्यत्वं कथं सम्भवति, अर्थात् वायुपरमाणूनामपि द्रव्यत्वं कथं सम्भवति, वायुपरमाणूनां नित्यत्वं कथं सम्भवति इति यथा प्रतिपादितं तथा कालस्यापि द्रव्यत्वं नित्यत्वं व्याख्यातव्यम्। अर्थात् यः कालः सिद्धः स च द्रव्यमेव भवेत्। तस्य द्रव्यत्वाभावे कालः सिद्ध्यन् कालः, अर्थात् एतादृश प्रत्ययानां निर्वाहकत्वेन सिद्ध्यन् कालः अनुमानेन कथम् अनुमातव्यम्? परत्वम् अपरत्वं समवायिकारणसापेक्षं, प्रतीतिसिद्धं क्षिप्रत्वं, प्रतीतिसिद्धं युगपत्वं, परत्वम् अपरत्वं च असमवायिकारणसापेक्षम्, अर्थात तदाश्रित द्रव्यं विहाय अन्यत् किमपि असमवाय कारणम् अपेक्षितं, सापेक्षं गुणत्वात्। तत्र कालः सिद्ध्यति, असमवायिकारणत्वेन कालः सिद्ध्यति। असमवायिकारण वस्तु तत्र एकं मनसि अपि नागतम्, अधुना आयाति। तत्र तादृश द्रव्यस्य निमित्तकारणत्वेन सिद्धं भवेत् इति भाति। परत्व असमवायिकारणं काल एव पिण्डेन द्रव्यसंयोगः, अर्थात् कालसंयोगः असमवायिकारणम् इति स्वीकर्तव्यम् इति। सम्यक् सम्यक्।
यतः असमवायिकारणं सर्वदा गुण एव भवति, कथं द्रव्यं भवति इति नाम किञ्चित् द्रव्यसंयोगः तत्र समवायिकारण असमवायिकारणम् इति वक्तव्यम्। तादृश द्रव्यम् असमवायिकारणीभूत संयोगाश्रितं द्रव्यं यदस्ति स कालः भवति। एवञ्च असमवायिकारणं तावत् संयोग एव, परत्वापरत्वयोः असमवायिकारणं तावत् संयोग एव। कस्य संयोगः इति पृष्टे किञ्चित् द्रव्यसंयोगः, स च तत्र किञ्चित् द्रव्यं तत् किं तत् इत्युक्ते कालः इत्येव वक्तव्यम् इति। सिद्ध्यत् काल इति द्रव्यं, तत् द्रव्यमिति कथं सिद्ध्यति इति चेत् असमवायिकारणभूतस्य संयोगस्य गुणत्वात् गुणाश्रयस्य द्रव्यत्वेनैव भाव्यम् इत्यतः गुणाश्रयीभूतः कालः द्रव्यमेव भवति इति प्रथमा युक्तिः। नित्यत्वं किमर्थम् इत्युक्ते यदि अनित्यः स्यात् तर्हि सर्वस्मिन् काले सर्वदा इति व्यवहारस्य निमित्तं न स्यात्। तस्मात् सर्वदा इति व्यवहारस्य निमित्तम् अथवा सर्वदा एतादृशव्यवहाराः भवन्ति, तादृशव्यवहाराणां निमित्तत्वेन अनित्यः कालः न सम्भवति इत्यतः नित्यस्य नित्यत्वमपि स्वीकार्यम् इत्येवं क्रमेण, अथवा तस्य अवयवजन्माभावादपि अवयवैः तस्य जन्म नास्ति इत्यतः तस्मादपि तत्र नित्यत्वं स्वीकर्तव्यमिति नित्यत्वं द्रव्यत्वं च पूर्वोक्तदिशा व्याख्यातम् इत्येवं द्रव्यत्व नित्यत्वे वायुना व्याख्याते, वायु उदाहरणेन व्याख्याते इत्यर्थः। तथापि सन्तु बहवः कालाः। इदानीं कालास्तावत् एकः कालः इति किमर्थं? कालः कालपरिमाणवः भवन्तु, बहवः कालाः सन्ति, वस्तुतः सन्ति कालकाल वयमपि कथयामः। कालाः क्षणाः भिद्यन्ते इति, प्रथमक्षणः द्वितीयक्षणः तृतीयक्षणः इति कालाः अनन्ताः भवन्ति। किमर्थं कालः एकः इति चेत् चिरादिप्रत्ययानां काल्लिङ्गानां सर्वत्र अविशेषात् अयं चिरञ्जीवति अयं चिरञ्जीवति अयं चिरञ्जीवति इति प्रयोगः यः यः चिरञ्जीवति तस्मिन् सर्वेष्वपि वस्तुषु अस्ति वर्तते इत्यतः तत्र चिरत्वं तावत् किञ्चित् एकविधं भवति, न तु अनेकविधं चिरत्वं। तस्मात् एवं रूपेण कालस्य अनेकत्वम् अस्माभिः वक्तुं न शक्यते। यद्यपि भाति काले भेदः, रात्रिः दिवा संध्याकालः इति, परन्तु तत् कालभेदः स्वाभाविकः नास्ति। सः केवलं सूर्योदयकारणेन काले भासमानः कालभेदः, रात्रौ सूर्योदयाभावकारणतः भासमानः कालभेदः, स च कालभेदः उपाधिप्रयुक्तः इत्यतः कालस्तु नित्यः एक एव। नित्ये काले एकस्मिन् उपाधिवशात् भेदाः दृश्यन्ते, कालोपाधिकारणतः एव काले क्षणादयः विद्यन्ते, वस्तुतः काले क्षणादिकं स्वाभाविकं नास्ति। अतएव वयं कालं यदा गणयामः किञ्चित् उपाधिं स्वीकृत्य एव गणयामः। यदि उपाधिर्नास्ति कालगणना अपि कर्तुं न शक्यते। किमर्थं पश्यन्तु, अतएव क्रिस्तपूर्व क्रिस्तोत्तर इति कालभेदव्यवस्था कृता। एडी इति एडी एवमेव शकादीनां निर्माणं, युधिष्ठिरशकः, विक्रमशकः, शालिवाहनशकः। शालिवाहनं पुरस्कृत्य जन्म आरभ्य तदुत्तरकालः तत्पूर्वकालः इति कालविभजनं कृत्वा उपाधिग्रहणपूर्वकमेव कालस्य विभजनं क्रियते, न तु साक्षात् काले विभागः अस्ति। स्वाभाविकः विभागः काले नास्ति। एवञ्च क्षणलवादिभेदोऽपि कालेषु उपाधिना एव सम्पादनीयः। तस्मात् कालस्य एकत्वं, कालस्य नित्यत्वं, कालस्य द्रव्यत्वम् इत्यादिकं स्वाभाविकं सिद्ध्यति। बहुत्वं तावत् औपाधिकम्, उपाधिवशादेव क्षणलवादिभेदेन कालस्य व्यवहारः इत्येवं कालः व्याख्यातः। इदानीं कथयति सर्वेषाम् उत्पत्तिमतां द्रव्याणां वस्तूनां च कालः सामान्यकारणम् इति। नित्येषु अभावात्
अनित्येषु भावात् कारणे कालाख्येति, अर्थात काल रूप हेतो हो, अर्थात सर्वोत्पत्ति कारणे कालः इत्याख्या। सर्वोत्पत्ति कारण वस्तु किंचित् अस्ति चेत् तस् काल एव। सर्वेषाम् उत्पत्तिमतां वस्तूनां किंचित् कारणं भवति चेत् कालः। कालो नास्ति चेत् उत्पत्तिरेव न जायते। उत्पत्तिः किंचित् कालमाश्रित्य भवति। तस्मात् कालमाश्रित्यैव उत्पत्तिर्जायते इत्यतः सर्वेषाम् उत्पद्यमानानां वस्तूनां काल एव कारणम्। अतएव नित्येषु अभावात्, नित्यवस्तुषु कालः न दृश्यते। किमर्थं? कदापि आकाशः इदानीं जातः परं नास्ति इत्यादि व्यवहारः एव नास्ति। अपि तु अनित्येषु सर्वत्र इदानीं जातः, श्वः उत्पन्नः, दिवा जातः, रात्रौ जातः इति कालग्रहणपूर्वकमेव उत्पत्तिर्दृश्यते। तस्मात् नित्येषु एतादृश व्यवहाराभावात् अनित्येषु एतादृश व्यवहारस्य सत्वात् सर्व उत्पत्तिमतां कारणे द्रव्ये कालः इत्याख्या। कालः इति तस्य नाम। एवञ्च सर्वोत्पत्ति कारणं, सर्वोत्पत्ति साधारण कारणम् इति तावन्मात्रं कालस्य लक्षणम्, अन्यत् सर्वं नापेक्षितम्। जन्यमात्रस्य जनकं किञ्चिदस्य तस् काल एव। तस्मात् जन्यमात्रजनकत्वं कालस्य लक्षणं भवति इति। सर्वेषां कालाश्रितत्वात्, सर्वेषां नाम उत्पत्तिमतां सर्वेषां कालाश्रितत्वात् काले कालसम्बन्धं विहाय तेषाम् उत्पत्तिरेव वक्तुं न शक्यते इत्यतः यस्य संयोगसम्बन्धे सति अयम् उत्पन्नः इति वक्तुं शक्यते। कालसम्बन्ध एव तत्र कारणं। तस्मात् कालसम्बन्धप्राप्तिरेव वस्तूनाम् उत्पत्तिप्राप्तिः इत्यर्थः। ततोप्यन्यत् किमपि नास्ति। तदेव वस्तूनाम् उत्पत्तिः। तस्मात् कालः तत्र सर्वकारणीभूतद्रव्यत्वेनापि स्वीकरणीयः। इतः परं दिग्विषये विचारः क्रियते। अत्र समापयामः। कालविषये अस्माभिः एकं गृहीतव्यम्। उत्पत्तयः लोके दृश्यन्ते। लोके तावत् वस्तूनाम् उत्पत्तिः कथं दृश्यते इत्युक्ते कदाचित् वस्तूनां ग्रहणं भवति, कदाचित् न भवति। वस्तूनां नाशोऽपि दृष्टः। यदि कालसम्बन्धो नास्ति, कदा उत्पन्नः कदा नष्टः इति कथं वक्तुं शक्यते? तस्मात् कालसम्बन्धप्राप्त्रे वस्तूनां सत्त्वप्राप्तिः अर्थात् उत्पत्तिः। कालविशेषे वस्तूनां कालसम्बन्धः न भवति चेत् वस्तूनां नाशः। अतः कालसम्बन्धं गृहीत्वा एव वस्तूनां अर्थात् अनित्यवस्तूनां सत्त्वं निर्धार्यते। तेन कालाभावे अनित्यवस्तूनां व्यवहारः एव न सम्भवति। नित्यवस्तूनां स्थितिस्तावत् भवति, परन्तु अनित्यवस्तूनां कालसम्बन्धाभावे अनित्यवस्तूनां स्थितिमेव निर्देष्टुं न शक्नुमः। अर्थात् अनित्यवस्तूनां स्थितिः इति या वर्तते सा कालाश्रिता अस्ति, कालाधीना अस्ति, कालावलम्बिनी अस्ति। तस्मात् कालः अङ्गीकर्तव्यः। अनित्यवस्तु किञ्चित् अङ्गीक्रियते चेत् तत् काले एव स्वीकर्तुं शक्यते। कालात् बहिः अनित्यवस्तुनः स्वीकारः एव न सम्भवति। तस्मात् अनित्यवस्तूनां सद्भाव एव काले लिङ्गम् इति वक्तुं शक्यते। तत् प्रत्ययादिकं सामान्यजनानां कृते दर्शयितुं प्रत्ययः उक्तः, अयम् उपरः अयं परः इति। तत् वस्तुतः सामान्य अनुमानं। तत् वस्तुतः काले लिङ्गं किमस्ति इत्युक्ते अनित्यवस्तूनां सद्भावः। अनित्यवस्तूनां सद्भाव एव कालस्य लिङ्गम् इति अस्माभिः द्रष्टव्यम्। अत्र प्रश्नाः सम्भवन्ति चेत् पश्यामः। नव्यन्याये व्याप्यजातिमत्वमिति किमर्थम् उच्यते पृथिव्यादिलक्षणेषु? एवं कथयामि। तत्र
द्रव्यत्व व्याप्य जातिमत्वम् इत्युच्यते। अर्थात् उदाहरणं गन्धवद्वृत्तिः द्रव्यत्वव्याप्या च या जातिः तादृशजातिमत्वम् इति लक्षणं सम्पन्नम्। किमर्थं द्रव्यत्वव्याप्यजातिमत्वं गन्धवद्वृत्तिजातिमत्वम् इत्येव वक्तुं शक्यते खलु इति प्रश्नः। अर्थात् गन्धवती गन्धवान् गन्धवत् पुष्पं गन्धवद्वृत्तिः जातिः नाम पृथिवीत्वं तादृश जातिः गन्धाभाववती पाषाणादौ अपि अस्ति। तस्मात् गन्धवद्वृत्ति जातिमत्वं पाषाणादौ अपि आयातमिति पाषाणे गन्धाभावेपि गन्धवद्वृत्ति जातिसद्भावात् लक्षणम् आयातम् इति वक्तुं शक्यते। परन्तु द्रव्यत्व व्याप्य जातिः इति कथनाभावे द्रव्यत्वं स्वीकृत्य अतिव्याप्तिः सम्भवति। कथं? गन्धवत् पुष्पं गन्धवद्वृत्तिः जातिर्नाम द्रव्यत्वजातिः अथवा सत्ता जातिः द्रव्यत्वजातिः। द्रव्यत्वजातिः द्रव्यान्तरे तादृशजातिमत्वं पृथिवीं विहाय जलादिष्वपि अस्ति इत्यतः जले गन्धवद्वृत्ति जातिमत्वम् आयातमिति पृथ्वीलक्षणं जले आयातमिति अतिव्याप्तिः। तद्वारणार्थं द्रव्यत्वव्याप्य जातिः इत्युच्यते। एवञ्च द्रव्यत्वं द्रव्यत्वव्याप्य जातिः इति वक्तुं न शक्यते। द्रव्यत्वं समवर्ति जातिः भवति, न तु द्रव्यत्वव्याप्य जातिर्भवति। द्रव्यत्वव्याप्य जातिर्नाम द्रव्यत्वादपेक्षया न्यूनदेशवृत्ति जातिः इत्यर्थः। एवञ्च गन्धवद्वृत्तिः गन्धवती पुष्पे विद्यमाना द्रव्यत्वव्याप्या च या जातिः इत्युक्ते पृथ्वीत्वजातिरेव भवति। जलत्वं स्वीकर्तुं न शक्यते। जलत्वं च गन्धवद्वृत्तिर्न भवति। यद्यपि पृथ्वी द्रव्यत्वव्याप्या भवति परन्तु गन्धवद्वृत्तिर्न भवति। गन्धवद्वृत्तिः द्रव्यत्वजातिः द्रव्यत्वव्याप्या न भवति। तस्मात् गन्धवद्वृत्तिः द्रव्यत्वव्याप्या च या जातिः पृथ्वी तादृशजातिमत्वं पाषाणादौ अस्ति इति लक्षणसमन्वयः इति वक्तुम् उभयमपि विशेषणम् अपेक्षितमिति उच्यते। एवं तादृश पुस्तकं नाम what are the books you do suggest for the subject नावगतं मया किम् अत्र कदा किमर्थं पुस्तकम् अपेक्षते अर्थात् एतत् पठनाय वा पठनाय इदानीं मूलमात्रं किञ्चित् व्याख्यानसहितं मया उपयुज्यते कस्मिन् विषये पुस्तकम् अपेक्षते इति न ज्ञातं मया एकवारं पृच्छतु धवल महोदय एतद् ज्ञातं खलु द्रव्यत्वव्याप्य इति Sir, slightly difficult, so not able to understand clearly. Okay, let me explain. There are see when Prithvi Lakshana is explained, Gandhavatvam iti Prithvi Lakshanam ityuchyate chet, Gandhavatvam is seen, experienced in Pushpa. Therefore, Pushpe Gandhavatvam asthiti Prithvi Lakshanam, tatra Pushpe Pushparupe Gandhe Prithvivyam ayati. Parantu Pashane, Pashana is Shilakhanda. Shilakhande Gandha nanubhuyate. Atho Vajra Manihi. Prithvi Lakshanam nayata. Avyapti. Gandhavatvam nasti chet tatra na avyaptihi jata iti prashna. Prithvi Lakshanasya avyapti. अव्याप्ति वारणार्थं किं करणीयं तत्र गन्धो नास्ति परन्तु गन्धवद्वृत्ति जातिस्तावद् अस्ति इति वक्तव्यं यथा गन्धवत् पुष्पं गन्धवद्वृत्तिः जातिः पृथ्वीत्वजातिः पुष्पे पृथ्वीत्वम् अस्ति समान पृथ्वीत्वजातिः सैव पृथ्वीत्वजातिः पाषाणे वज्रे अस्ति इत्यतः पृथ्वीत्वजातिमत्वं वज्रेपि आयातमिति गन्धवत्वरूपलक्षणाभावेपि गन्धवद्वृत्तिजातिमत्वरूपलक्षणं पृथ्वीलक्षणं पाषाणादौ वज्रेपि अस्ति इत्यतः सर्वत्र अस्ति इत्यतः
लक्षणसमन्वयः सर्वपृथिव्यां पृथ्वीत्वजातिर्स्थिते लक्षणसमन्वयः इति जातिघटितलक्षणम् इदम् उच्यते. I think this much you understood, right? Right, I understand this, sir. So the extension of this is, so in jati we have two visheshanas. One visheshana is gandhavadvrittihi. Dvitiya visheshanam dravyatva vyapya. किमर्थं द्वितीय विशेषणं दत्तं? प्रथम विशेषणं तावत् पूर्वमेव अस्ति, गन्धवद्वृत्तिः जातिवत्. केवलं जातिमत्वं पृथ्वीलक्षणम् इत्युच्यते चेत् जातिः सर्वत्र अस्ति, ततः जातिमत्वं लक्षणम् इति वक्तुं न शक्यते. तत् जलेपि अस्ति, तेसि अपि अस्ति. तस्मात् गन्धवद्वृत्तिजातिमत्वम् इति वक्तव्यं. गन्धवद्वृत्तिजातिः नाम पृथ्वीत्वजातिः. पृथ्वीत्वजातिः जलादिषु नास्ति इत्यतः तत्र अतिव्याप्तिर् न सम्भवति. पृथ्वी द्रव्यत्वव्याप्या इति विशेषणं किमर्थम् इति चेत्, see, when gandhavadvritti jati, if we consider only this much, then jati which is present in gandhavat. Now jati, you consider not only prithvitva jati, you can take the example of dravyatva. Dravyatva jati is also gandhavadvritti. Gandhavat pushpam. Pushpavritti jati means dravyatva also. This dravyatva is located not only in Prithvi but in Jala, Tejas, etc. Then Tejasi Jalecha Gandhavadvritti Jatimatvam asti ityatah Prithvi Lakshanasya punaha avyaptihi prapta, ativyaptihi prapta. Prithvi Lakshanasya ativyapti varanaya, dravyatvam swikritya ativyapti varanaya, we need to avoid dravyatva now. How to avoid? Gandhavadvrittihi jati means it should not be dravyatva. Now to avoid dravyatva, one visheshana is added, dravyatva vyapya. The jati should be dravyatva vyapya. Vyapya means nyunavritti. It should be subset of dravyatva. And dravyatva is not subset of dravyatva. Dravyatva is superset. What is subset then? Prithvitva, Jalatva, Tejasva, etc. are the subsets. And this jati should be the subset of the Dravyatva. Then we cannot consider Dravyatva. We have to consider only Prithvitva, Apta, Tejasva, etc. Then there is another Visheshana, Gandhavadvritti. Then it avoids all other jatis, Jalatva, Tejasva, etc. Only Prithvitva is remaining. With this, we are avoiding Dravyatva and other jatis by adding Gandhavadvritti. These two Visheshanas hold good in case of Prithvi, and these two Visheshanas avoid all other jatis which are not intended. This is how the two Visheshanas are given. Okay, sir. So Dravyatva Vyapya would mean subset of Dravyatva. Yes. Yes. Right. So now it clarifies. Thank you, sir. Astu tarhi adyatanam vyakhanam samapayama. Namo. I will come back to your questions. I have not taken that. I will take those questions all together. Thank you, sir. Good day, sir.